नमस्ते प्रिय प्रेक्षक। अत्र ज्योतिषशास्त्रे चतुर्ग्रहयोगचर्चामेव अहं करोमि। अत्र चतुर्ग्रहयोगे आदित्य कुज बुध शनीनां चतुर्ग्रहाणां योगः कीदृशः भवति, योगेऽस्मिन् जातः नरः पुमान् अस्य स्वभावः कीदृशः भविष्यति इति चर्चामेव अस्मात् श्लोकात् अवगन्तुं शक्यते। प्रथमतः भवन्तः श्लोकं पठन्तु। योद्धा प्राज्ञस्तीक्ष्णो नीचाचारः कविप्रधानश्च मन्त्री च भूपतिर्वा बुधार्ककुजसौरि संयोगात् जायते। अत्र बुधस्य अर्कस्य सूर्यस्य कुजस्य सौरिः इत्यस्य सूर्यस्य अपत्यं पुमान् सौरिः शनीश्वरः शनेः च योगादि जातः नरः कीदृशः भवति, सः पुमान् योद्धा भवति। युध्यते इति योद्धा, सः युद्धोत्सुकः भवति। अस्य सत्त्वगुणः वर्तते। युद्धं कर्तुं सः उत्सुकः भवति इत्यर्थः। योद्धा सः युद्धमुखे अग्रिमे एव सः वर्तते, सः सेनानी भवति इत्यर्थः। पुनः सः जनः प्राज्ञः भवति। प्रज्ञा अस्य अस्ति इति प्राज्ञः, सः पण्डितः भवति। प्रकर्षेण ज्ञानम् अस्य अस्ति इति प्राज्ञः, सः बुद्धिमान् भवति, पण्डितः भवति। पुनः सः तीक्ष्णः भवति, सः तीक्ष्णस्वभावयुक्तः भवति, तैक्ष्ण्ययुक्तः भवति इत्यर्थः। पुनः सः नीचाचारः भवति। नीचः आचारः यस्य सः नीचाचारः, सः नीचानाम् आचारे उत्सुकः भवति। अनुचितकुलकर्मः एव भवति नीचः। एतादृशविषयेषु सः आसक्तः भवति, तल्परश्च भवति इत्यर्थः। पुनः सः कविः भवति। कवयते इति कविः, सः रचनापटुः भवति इत्यर्थः। कवित्वगुणसम्पन्नः भवति अयं जनः। पुनः सः प्रधानश्च भवति। सः समाजे प्रधानतया समाजे सः विराजते। अस्य जनस्य ईदृशगुणाः भवन्ति, अतः ईदृशगुणैः सम्पन्नः सः समाजे समूहे प्रधानः भवति इत्यर्थः। पुनः सः मन्त्री च भूपतिः भवति। भुवं पादि इति भूपतिः, सः राजा अथवा राजतुल्यश्च भवति। सः मन्त्री च भवति। मन्त्रयते इति मन्त्री, अस्य मन्त्रज्ञानमस्ति। सः उपदेशरूपेण अस्य मन्त्रस्य प्राधान्यं वर्तते, अतः एव मन्त्री इति रूपेण सः मन्त्रं ददाति, मन्त्री च भवति इत्यर्थः। अस्मिन् लोके समाजे मन्त्रिणः प्राधान्यं सम्यक् रीत्या अस्ति। समस्तमेखलासु मन्त्रोपदेशकानां बाहुल्यानि द्रष्टुं शक्यन्ते। अतः योगेऽस्मिन् जातः नरः मन्त्री भवति इत्यर्थः। धन्यवादः।